Hari Om, welcome back. Hope you have practiced the previous slokas. Today let's learn how to chant sloka 28. As usual, let's start with the prayer and the recap. And in today's recap, we have sloka 27. So prayer. Om Shri Krishna Parabrahmane Namah Shrimad Bhagavad Gita अथ प्रथमोऽध्यायः अर्जुन विषादयोगः श्लोक 27 हरिक श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान्. Sloka 28. Let's learn how to chant this today. कृपया परयाविष्टः विषीदन्निदमब्रवीत्. अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितम्. So let's chant it one by word. कृपया परयाविष्टः कृपया परयाविष्टः विषीदन्निदमब्रवीत् विषीदन्निदमब्रवीत्. अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितम् युयुत्सं समुपस्थितम्. Let's chant the whole sloka. कृपया परयाविष्टः विषीदन्निदमब्रवीत्. अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितम्. Let's chant it once more. कृपया परयाविष्टः विषीदन्निदमब्रवीत्. अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितम्. So this is for today. Please do practice this and don't forget to like, share and subscribe our channel.